दीपं दर्शयामि धूपदीपानन्तरशुद्धा आचमनीयं समर्पयामि नैवेद्यं गायत्र्याप्रोक्तम् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जनः प्रचोदयात् सत्यं द्वतेन परिषिञ्चामि अमृतमस्तमृतोपस्तरणमितिमन्तपस्य सुतावाहितेभ्यः सर्वेभ्यो देवता प्रीत्यर्थं नारिकेल निवेदनं समर्पयामि नारिकेल निवेदनं समर्पयामि कदली फलनिवेदनं समर्पयामि अरटिपंड्लु कोब्बरी पुनस्नाम वारिकि 5 सार्లు చేసి విచండి ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि उत्तरोपद्रं समर्पयामि हस्तवृक्षालयं पादवृक्षालयं मुखे शुद्धा आचमनीयं समर्पयामि ताम्बूलं समर्पयामि भोग्यफले सकलफले नागवल्ली दलयुतं मुक्ताचरणसमायुक्तं ताम्बूलं प्रदक्षिणं कलसन्दग्रहीतं ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्धा आचमनीयं समर्पयामि नीराजनं दर्शयामि नीराजनं हिरण्यपात्रं पूर्णं ददाति मधव्योधाने जयगदां ब्रह्मणमुपहरति एकधैवैजमायस्तेजो ददाति सोमर्कलशास्य आचमनि अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः इति नीराजनं दर्शयामि नीराजनानन्तरं शुद्धा आचमनीयं समर्पयामि नमः पार्वतीपतये हर हर महादेव जय रमारमण गोविन्दो हरि जय आञ्जनेय गोविन्दो हरि नमः पार्वतीपतये हर हर महादेव जय मंत्रपुष्पं दादावृत्ताद्यमुदाजहारा मंत्रपुष्पं दादापुरस्ताद्यमुदाजहारा चक्रप्रविद्वान् प्रतिशस्त्रः तमेवं विद्वान् भवति नान्यः पन्थाय नायुज्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरिं विश्ववेवेदं पुरुषत्वविश्वमुपजीवति पदिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मा